ओम हरि ओम सहस्रशीरखा पुरुषः सहस्राक्षः सहस्रपाद सभूमिकुं सर्वतस्त्वा तयतिष्ठदशङ्कुलं पुरुषैर्वेदगुं सर्वं यद्भूतं यज्वाभ्यम् उताद्वितत्वशेषानो जगन्नेनाधिरोहति एतावानस्य महिमान्तो यायांश पुरुषः पादो स विश्वभूतानि त्रिपादशिरामृतं दिवि त्रिपादोद्भवति पुरुषः पादो सिंह भवपुनः ततो विक्रमं विक्रामत्ताशनानशने हवि ततो विराड जायत विराजो हरिपुरुषः सजातो अत्यरिजलपश्चात् भूमिमथो पुरः तस्माज्ज्ञा सर्वभूताः संश्रितं त्रिगदायं पशुस्ताञ्जगरे वाजव्यानारण्याग्रम्याश्चर्ये तस्माज्ज्ञा सर्वभूतारितः सामानि जैनीरे छन्दागुंसि जैनीरे तस्मादयायत तस्मादश्वा आयायन्त जीगीतो भयादतः भावो हजनीरी तस्माजाता आया भया तं जगिरं वैः परोक्षं कुरुवं जातमग्रता तेन देवा आययन्त साध्यारिकायश्चरे यत्पुरुषं व्यदतो प्रतिराजकल्पयन् मोघं किमस्यासि किं बाहो किमोरोपाद उजेते ब्राह्मणोऽस्य मुखमासीत् बाहुरायण्यहाङ्गिता ओरोदालयद्विषः पद्यागुं शोभ्यो चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत रोद्राम्बारुष्टप्राणश्च मोगाजगिरयायत नाभ्यायासीदन्तरिक्षगं शीर्ष्णो जौः समवर्तत सत्याङ्गो निर्दिशः श्रोत्रान् तथा लोकान् अकल्पयन् यद्गुरुकेन देवायज्ञमतन्वत वसन्तो शासीलायं ग्रीष्मैत्मः शरद्कविः सप्तस्यासं वैलयश्रीः सप्तसमिदः पिताः देवायज्ञतन्तन्नवाना अवधनं पुरुषं भजुं जैनेन यज्ञमययन्त देवासानि धर्माणि प्रथमा यासन्नादेहनाकं महिमानः सचन्तैप्रपूर्वे साध्याः सन्ति देवाः वसोः पवित्रमति शतधारं वसोः पवित्रमति सहस्रधारं देवसत्त्वा सविता पुनादो वसोः पवित्रेण शतधारेण सुभवा कामदुक्षाः स्वाहा प्रणाम करें अग्निदेव को। ओम श्रद्धामेनां प्रज्ञा विद्या पुष्टे श्रियं फलं देहि मे आयु आरोग्यं देहि मे अव्यवाह